श्रीगणेशाय नमः। शनैश्चरस्तवराजः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णं पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौरेर्नाम बलैर्युताम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टे कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनौ रौद्रो दीर्घश्मश्रुरजटाधरः मन्दो मन्दगते खञ्जो तृप्ता संवर्तको यमः गृहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकाश्रुतः केतुर्देवपतिर्बाहो कृतान्तो नैरतस्तथा शशी मरुत्कुबेरश्च ईशानः सूर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनस्थितिर्गतिर्महाकायो महाबलः महाप्रभो महाकालो कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरोक्षदयिता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समिपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाक्रिया सिन्धुर्नीलाञ्जनयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषशतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधान्यगृहाणां च यः पठेत्तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षोऽभूत् शनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधेत् नारद उवाच
ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णं पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौरिर्नाम बलैर्युताम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टे कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनौ रौद्रो दीर्घश्मश्रुरजटाधरः मन्दो मन्दगते खञ्जो तृप्ता संवर्तको यमः गृहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काप्यो भानुजः सिंहिकाश्रुतः केतुर्देवपतिर्बाहो कृतान्तो नैरतस्तथा शशी मरुत्कुबेरश्च ईशानः सूर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनस्थितिर्गतिर्महाकायो महाबलः महाप्रभो महाकालो कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरोक्षदयता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समिपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाक्रिया सिन्धुर्नीलाञ्जनयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेच्छायासु तस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषशतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधान्यगृहाणां च यः पठेत्तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षोऽभूत् शनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधेत्तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः
धीरः सनश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णं पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौरिर्नाम बलैर्युताम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टे कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनौ रौद्रो दीर्घश्मश्रुरजटाधरः मन्दो मन्दगते खञ्जो तृप्तः संवर्तको यमः गृहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकाश्रुतः केतुर्देवपतिर्बाहो कृतान्तो नैरतस्तथा शशी मरुत्कुबेरश्च ईशानः सूर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनस्थितिर्गतिर्महाकायो महाबलः महाप्रभो महाकालो कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरोक्षदयता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समिपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाक्रिया सिन्धुर्नीलाञ्जनयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषशतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधान्यगृहाणां च यः पठेत्तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षोऽभूत् शनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरस्येमं चकारस्तवमुत्तमम्
शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभः श्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णं पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं सौरेर्नाम बलैर्युताम् सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टे कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनौ रौद्रो दीर्घश्मश्रुरजटाधरः मन्दो मन्दगते खञ्जो तृप्तः संवर्तको यमः गृहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकाश्रुतः केतुर्देवपतिर्बाहो कृतान्तो नैरतस्तथा शशी मरुत्कुबेरश्च ईशानः शूर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनस्थितिर्गतिर्महाकायो महाबलः महाप्रभो महाकालो कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरोक्षदयता त्रयोदशि तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समिपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाक्रिया सिन्धुर्नीलाञ्जनयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषशतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधान्यगृहाणां च यः पठेत्तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षोऽभूत् शनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधेत् तदा।